पञ्चदेवैः कृता श्रीगणेशस्तुतिः। श्रीगणेशाय नमः। पञ्चदेवा ऊचुः। नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितं पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन्मदीयं तेन भाविता। सदा मोहविनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः। नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशा नात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परम्। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहविनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते। मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे। हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकम्। सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठेत् स्तोत्रमेतद्वै स मे मान्यो भवेत् सुरा। वाञ्छितां पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशा नात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परम्। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहविनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते। मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे। हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकम्। सनाथा हि वयं तेन। सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीदेवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेदात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितं पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशा नात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहविनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते। मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे। हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं। सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीदेवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेदात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितं पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशा नात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहविनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च परायते। मनोवाणी विहीनाय विघ्नेशाय नमो नमः। नानामायाधरायेव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादु राशिदेवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च परायते। मनोवाणी विहीनाय विघ्नेशाय नमो नमः। नानामायाधरायेव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादु राशिदेवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं। नाविशेषायति नमः। महती चैकदन्ताय शूर्पकर्णायते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च परायते मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन्मदीयं तेन भाविता सदा मोहर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महती चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च परायते मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं किमर्थं मनसि भ्रान्ता। जाता पूर्णात्मका अपि श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता सदा मोहर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितं पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता सदा मोहर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशा नात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परम्। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहैर्विनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः। नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते। मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे। हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकम्। सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यहं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशा नात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परम्। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहैर्विनिर्मुक्ता भवितारश्च मत्समा। पञ्चदेवा ऊचुः। नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते। मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे। हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं। भक्तेभ्यः प्रीतिदायकम्। सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीदेवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहैर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च पराय ते। मनोवाणीविहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे। हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकम्। सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीदेवो गजाननः। तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः। तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत्। स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा। वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया। भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं। किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन् मदीयं तेन भाविता। सदा मोहैर्विनिर्मुक्ता भवितारस्य मत्समा। पञ्चदेवा ऊचुः नमस्ते वक्रतुण्डाय त्रिनेत्रं दधते नमः। चतुर्भुजाय देवाय पाशाङ्कुशधराय च। लम्बोदर नमस्तुभ्यं नाविशेषाय ते नमः। महते चैकदन्ताय शूर्पकर्णाय ते नमः। सिन्दूरारुणदेहाय रक्तवर्णधराय च। महाकायाय सूक्ष्माय गणेशाय नमो नमः। सिद्धिबुद्धियुतायैव विभूतिसहिताय च। चिन्तामणिधरायैव तथा चिन्तामणि नमः। अव्यक्ताय परेशाय परेषां च परायते मनोवाणी विहीनाय विघ्नेशाय नमो नमः। नानामायाधरायैव मायिनां मोहकारिणे हेरम्बाय नमस्तुभ्यं ब्रह्मणां पतये नमः। दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथा हि वयं तेन सर्वनाथाय ते नमः। भवतां तु पुरः प्रादुरासीद्देवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः तानुत्थाप्य स्वयं दुण्डिर्वचनं चेदमब्रवीत् स्तोत्रेण भावितो देवा प्रीतो वेनात्र संशयः। यः पठे स्तोत्रमेतद्वै शमे मान्यो भवेत्सुरा वाञ्छितां पूरयिष्याम्यं ते मे सायुज्यमवाप्नुयात्। शृणुध्वं मे वचो रम्यं मां गर्वं कुरुत प्रिया भवन्तो मदधीनाश्च कालांशानात्र संशयः। क्रीडार्थं निर्मिताः सर्वे स्पर्धमाना परस्परं किमर्थं मनसि भ्रान्ता जाता पूर्णात्मका अपि। श्राव्यं ज्ञानं रहस्यं यन्मदीयं तेन भाविता सदा मोहर्विनिर्मुक्ता भवितारस्य मत्समा।